नमोऽस्तु ते हनुमते दयावते मनोगते सुवर्णपर्वताकृते नभस्वतः सुतायते न चाञ्जनेयते समो जगत्प्रये महामते पराक्रमे वचः कमे समस्तसिद्धिसङ्ग्रमे रविं ग्रसिष्ठुरुत्पतन् फलेच्छया शिशुर्भवान् रवेर्गं हेतवानहो समस्तवेदशास्त्रं भवन्मनोज्ञभाषणं बभूव कर्णभूषणं रघूत्तमस्य मानसाम्बुजस्य पूर्णतोषणं दरात्मजापतिं भवान् विभावयन् जगत्पतिं जगाम रामदासतं समस्तलोकविश्रुतां विलज्ज्ववारधिं जवात विलोक्य दीनजानकीं दशाननस्य मानसं ददाह लङ्घया समम् विलोक्य मातरं कृशां दशाननस्य तध्वने भवानभाषत प्रियं मनोहरं च संस्कृतं समस्तदुष्टरक्षसां विनाशकालसूचनं चकार रावणाग्रतः नयेन वा भयेन वा महाबलो महाचलं समुह्य चौषधीप्रभं भवान् ररक्ष लक्ष्मणं भयावहे वहावहे महापकारिणं तदा भवन्तमात्मबान्धवं समस्तलोकबान्धवोऽप्यमन्यता स्वयं विभुः भवान् च यत्र यत्र तच्छृणोति रामकीर्तनं करोति तत्र तत्र भोः सभाश्रमस्तकाञ्जलिं प्रदेहि मे ज्ञानसुता त्वदीय भक्तिवैभवं विदेहि मे निर्विघ्नं च रामदासताम् अगण्यपुण्यवान् भवान् अनन्यधन्यजीवनः विमुच्य मौक्तिकस्रजं ददौ धर्मधरात्मजा मुदा भवन्तमालिघ्नायध रघुत्तमः स्वयं वदन् इदं हि मे हनूमतः प्रदेय सर्वमित्यहो विदेह राजनन्दे नी मनोहरे वरे परे विदेह मुक्तिदायके विदेहि मे मनोहरे क्षणं क्षणं निरीक्षणं भवेद् यथा मयि प्रभो तथा निवेदयस्व मद्दशां दशानान्तके इदं च पञ्चचामरं गृहाणदासकल्पितं समीरणात्मसम्भवः प्रमोदमानचेतसा रिपून् षडान्तरान् विनाशयसु दोद्धमान् पुनर्भव्याख्यकर्धमात् विमुच्य पाहि पाहि माम्। जय श्री राम, जय श्री राम, जय श्री राम, जय श्री राम।